ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ ಇದು ತುಂಬಾ ಅಪರೂಪದ ಷಷ್ಟಿ ಯಾಕಂದ್ರೆ ಇವತ್ತು ಕಾರ್ತಿಕ ಷಷ್ಠಿ ಮತ್ತು ಇಂದು ತುಂಬಾ ಅಪರೂಪಕ್ಕೆ ಷಷ್ಟಿಯ ದಿನ ಸಾಧ್ಯಯೋಗ ಬಂದಿದೆ ಇವತ್ತು ನಾನು ಜಯಸ್ಕಂದ ಮಂತ್ರವನ್ನು ಜಪಿಸಿದ್ದೇನೆ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ತಲಾ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿದ್ರೆ ಸೋಲುವ ಕೆಲಸದಲ್ಲೂ ಗೆಲುವು ಸಿಗ್ತದೆ ಭಕ್ತರಿಗೆ ಎಲ್ಲ ಇಚ್ಛಿತ ಫಲಗಳು ದೊರೆಯುತ್ತವೆ ಧರ್ಮದ ದಾರಿಯಲ್ಲಿ ನಡೆಯುವ ಸದ್ಬುದ್ಧಿ ಬರುತ್ತದೆ ಮತ್ತು ದಾರಿದ್ರ ನಾಶವಾಗುತ್ತದೆ ಜೊತೆಗೆ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ದಿನ ಕೇಳಿದ್ರೆ ಕಷ್ಟಗಳು ಬರುವ ಮೊದಲೇ ನಾಶವಾಗಿ ಹೋಗುತ್ತವೆ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಆದಿತ್ಯ ದೇವರಿಗೆ ಯಾವ ದಿಕ್ಕಿಗೆ ಮುಖ ಮಾಡಿ ಜಲಾರ್ಪಣೆ ಮಾಡಬೇಕು ಎಂದು ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಏ ಪೂರ್ವ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ನಾಗರಾಜ ಮಹಾರಾಜ ನಾಗರಾಜ ಮಹಾರಾಜ ಅವರೇ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ಸ್ಕಂದ ದೇವರ ಧ್ವಜದ ಹೆಸರೇನು ಎ ಮಯೂರ ಧ್ವಜ ಬಿ ಪಾರಿಜಾತ ಧ್ವಜ ಸಿ ಕೈಡರ್ಯ ಧ್ವಜ ಡಿ ಕುಕ್ಕುಟ ಧ್ವಜ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಜಯಸ್ಕಂದ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಜಯಸ್ಕಂದಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನೆಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಆನ್ಲೈನ್ ಇಂದ ಅರಶಿನವನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಅರಶಿನವನ್ನು ಖರೀದಿಸಬಹುದು ಕೃಷ್ಣೇವಾಯ ಶ್ರೀಕೃಷ್ಣ ಜ್ಯೋತಿಷ್ಯಾಲಯ ಉಡುಪಿಯ ಪ್ರಖ್ಯಾತ ಜ್ಯೋತಿಷ್ಯ ವಿದ್ವಾಂಸರು ದೈವಜ್ಞ ಶ್ರೀ ವಿದ್ಯಾತೀರ್ಥ ಪ್ರಸನ್ನ ಭಟ್ ನಿಮ್ಮ ಸಮಸ್ಯೆ ಯಾವುದೇ ಇದ್ದರೂ ತುಳುನಾಡಿನ ದೈವಾರಾಧನೆಯಿಂದ ಹಾಗೂ ಶ್ರೀಕೃಷ್ಣ ದೈವಿಕ ಶಕ್ತಿಯಿಂದ ಶಾಶ್ವತ ಪರಿಹಾರ ಮಾಡಿಕೊಡುತ್ತಾರೆ ಜಯ ಭಕ್ತೇಶಿ ಭಂಜನಾ ಜಯ ಧರ್ಮವತಾಂ ಶ್ರೇಷ್ಠ ಜಯ ನಾಶನಾ ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्थञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तातिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तातिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्थञ्जना जय धर्मवतां श्रेष्ठजय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तातिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताति भञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताति भञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेष्ट वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्च वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तातिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्च वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्च वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ श्रेष्ठजय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ श्रेष्ठजय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताटिभञ्जना जय धर्मवतां श्रेष्ठजय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताटिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्थञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तातिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताटिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताटिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय, जय भक्तेश्व वरद जय भक्तार्थञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्थभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताटिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्थञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तातिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्थञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्थजना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्थञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्थंजना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश वरद जय भक्तार्थञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश वरद जय भक्तातिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेष्ट वरद जय भक्तार्थञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेष्ट वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेष्ट वरद जय भक्तार्थञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तातिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तातिभञ्जना धर्म जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तातिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तातिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताति भञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्थञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्च वरद जय भक्तातिभञ्जना जय धर्मवतां श्रेष्ठजय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्थञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तातिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्थञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्थजना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्थञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तातिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्थञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तातिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्च वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठजय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्थंजना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ श्रेष्ठजय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना धर्म जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेष्ट वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्थञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्थंजना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताटिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेष्ट वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेष्ट वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तातिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताति भञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताभञ्जना जय धर्मवतां श्रेष्ठ जय, जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्थञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तातिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तातिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तातिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्ताटिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ॐ जय स्कन्दाय नमः जय भक्तेश्व वरद जय भक्तार्तिभञ्जना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना ओम जय स्कंदाय नमः जय भक्ते वरद जय भक्तार्ति भञजना जय धर्मवतां श्रेष्ठ जय दारिद्र्यनाशना नाशना ओम जय स्कंदाय नमः